लिब्रियोफिस राइटर विषयके मौखिकपाठे स्वागतम्। अस्मिन् पाठे वयं पठामः राइटर परिचयम्, राइटर मध्ये विविध टूलबार्स, नूतनः विद्यमानः च प्रलेखः कथम् उद्घाट्यः, प्रलेखः कथं रक्ष्यः, अपि च राइटर मध्ये प्रलेखः कथं पिधातव्यः। लिब्रियोफिस राइटर लिब्रियोफिस सम्पुटस्य वर्ड प्रोसेसर अङ्गम् अस्ति। यथा माइक्रोसॉफ्ट ऑफिस सम्पुटे माइक्रोसॉफ्ट वर्ड तथेदम्। इदं निश्शुल्कम् अपि च ओपेन सोर्स सॉफ्टवेयर अस्ति, येन इदं विभक्तुं, परिवर्तयितुं, वितरितुं च शक्यं विना प्रतिबन्धम्। इदं निश्शुल्कम्, अतः अनुज्ञाशुल्कं विना अस्य उपयोगः शक्यः। लिब्रियोफिस सम्पुटस्य प्रारम्भार्थं स्वस्य ऑपरेटिंग सिस्टमत्वेन माइक्रोसॉफ्ट विंडोज 2000 अथवा तस्य प्रगतसंस्करणं यथा एमएस विंडोज एक्सपी अथवा एमएस विंडोज 7 अथवा GNU लिनक्स उपयोक्तुं शक्येत। अत्र वयं ऑपरेटिंग सिस्टमत्वेन GNU लिनक्स तथा च लिब्रियोफिस सम्पुट संस्करणं 334 उपयुञ्ज्महे। यदि लिब्रियोफिस सम्पुटं न संस्थापितं तर्हि सिनेप्टिक पैकेज मैनेजर उपयुज्य राइटर संस्थापयितुं शक्यम्। सिनेप्टिक पैकेज मैनेजर इत्यस्य अधिकज्ञानार्थं कृपया लिनक्स ट्यूटोरियल्स पश्यतु। अस्मिन् जालपुटे सूचनाः अनुसृत्य लिब्रियोफिस सम्पुटम् अवारोपयतु च। लिब्रियोफिस सम्पुटस्य प्रथमपाठे सविवरणं सूचनाः उपलभ्यन्ते। स्मरतु, संस्थापनसमये राइटर संस्थापयितुं कंप्लीट इति पर्यायं चिनोतु। यदि प्रागेव लिब्रियोफिस सम्पुटं संस्थापितं तर्हि पटले उपरितनवामकोणस्थं एप्लिकेशन्स् इति पर्यायं नुदित्वा ततश्च ऑफिस ततश्च लिब्रियोफिस पर्यायं नुदित्वा भवान् लिब्रियोफिस राइटर प्राप्स्यति। विविध लिब्रियोफिस अङ्गैः नूतनः संवादपिटकः उद्घाट्यते। लिब्रियोफिस राइटर अभिगन्तुं टेक्स्ट् डॉक्युमेंट पर्यायं नुदतु यत् तत् सम्पुटस्य वर्ड प्रोसेसर अङ्गम् अस्ति। इदं मुख्य राइटर गवाक्षे एकं रिक्तं प्रलेखम् उद्घाटयेत्। राइटर गवाक्षे टाइटल बार इव विविध टूलबार्स सन्ति। मेन्यु बार, स्टैण्डर्ड् टूलबार, फॉर्मेटिंग बार, स्टेटस बार मध्ये च अधिक उपयुज्य पर्यायाः सन्ति, यान् वयं पाठ प्रगतिगुणं पठेम। अधुना राइटर मध्ये नूतनः प्रलेखः कथम् उद्घाट्यः इत्यनेन पाठम् आरभामहे। स्टैण्डर्ड् टूलबार मध्ये न्यू चित्रकं नुदित्वा अथवा मेनु बार मध्ये फाइल पर्यायं नुदित्वा ततश्च न्यू पर्यायं नुदित्वा ततश्च अन्ते टेक्स्ट् डॉक्युमेंट पर्यायं नुदित्वा नूतनं प्रलेखं भवान् उद्घाटयितुं शक्नोति। भवान् पश्यति यत् पर्यायद्वयेन अपि नूतनः राइटर गवाक्षः उद्घाट्यते। अधुना सम्पादनक्षेत्रे किञ्चन अक्षरं टङ्कयतु। अथ वयं रेज्यूमे टङ्कयामः। एकवारं प्रलेखे लिखितं चेत् भविष्यत् उपयोगाय भवता इदं रक्ष्यम्। इमां सञ्चिकां रक्षितुं मेनु बार मध्ये फाइल इत्यत्र नुदतु, ततः च सवे एस् पर्यायं नुदतु। पटले संवादपिटकः दृश्येत, यत्र नमे क्षेत्रे सञ्चिकानाम टङ्कनम् आवश्यकम्। अथ रेज्यूमे इति नाम टङ्कयतु। नमे क्षेत्रस्य अधः सवे इन् फोल्डर क्षेत्रमस्ति, यत्र धारिकानाम टङ्कनम् आवश्यकं, यत् युष्मत् रक्षितसञ्चिकां समाविशेत्। अथ सवे इन् फोल्डर क्षेत्रे अधस्तनबाणं नुदतु। मेनु बार मध्ये धारिका आवली दृश्येत, यत्र भवान् स्वसञ्चिकां रक्षितुं शक्नोति। अधुना डेस्कटॉप पर्यायं नुदामः। सञ्चिका उत्पीठे रक्षिता भवेत्। ब्राउज़ फोर ओथर फोल्डर्स् अपि चेतुं शक्येत। धारिकां च चिनोतु, यत्र भवान् स्वप्रलेखं रक्षितुम् इच्छति। अधुना संवादपिटके फाइल टाइप पर्यायं नुदतु। इदं सञ्चिका प्रकार पर्यायाणाम् आवलीं फाइल एक्सटेन्शन्स् वा दर्शयेत्, यस्मिन् सञ्चिका रक्षितुं शक्या। लिब्रियोफिस राइटर मध्ये ओडीएफ टेक्स्ट् डॉक्युमेंट इति डिफॉल्ट् फाइल टाइप अस्ति, यत् .odt इति एक्सटेन्शन् कल्पयति। ओडीटी ओपन डॉक्युमेंट फॉर्मेट् अथवा ओडीएफ फॉर्मेट् इत्यनेन सम्बध्यते, यत् वर्ड डॉक्युमेंट्स् निमित्तं ओपेन स्टैण्डर्ड् इति विश्वमानितम्।
e-गवर्नेन्स मध्ये ओपेन स्टैण्डर्ड्स् निमित्तं भारतसर्वकारेण अपि इदं मानितम्। .odt टेक्स्ट् डॉक्युमेंट्स् इति रक्षकं यत् लिब्रियोफिस राइटर मध्ये उद्घटति तद्विहाय भवान् स्वसञ्चिकां .doc तथा च .docx प्रकारेण अपि रक्षितुं शक्नोति यत् एमएस ऑफिस वर्ड प्रोग्राम मध्ये अपि उद्घाट्येत। अन्यत् प्रसिद्धं फाइल एक्सटेन्शन् .rtf अस्ति यत् रिच् टेक्स्ट् फॉर्मेट् अस्ति यत् बहुत्र प्रोग्राम्स् मध्ये अपि उद्घाटितं भवति। अधुना ओडीएफ टेक्स्ट् डॉक्युमेंट पर्यायं नुदतु। भवान् द्रक्ष्यति यत् ओडीएफ टेक्स्ट् डॉक्युमेंट इति सञ्चिका प्रकारः अस्ति, अपि च कंसे फाइल टाइप पर्यायस्य पार्श्वे .odt दृश्यते। अधुना सवे पिञ्जं नुदतु। इदं भवन्तं सञ्चिकानाम्ना सह राइटर गवाक्षं प्रति टाइटल बार मध्ये यादृच्छिकम् एक्सटेन्शन् प्रति च नयेत्। अधुना भवान् राइटर गवाक्षे अक्षरं लेखितुं सिद्धः। एतद्विहाय उपरितन चर्चित प्रकारेषु .html यत् वेब पेज फॉर्मेट् अस्ति तद्द्वारा अपि राइटर प्रलेखानां रक्षणं शक्यम्। यथा पूर्वं स्पष्टीकृतं तथैव इदं करणीयम्। मेनु बार मध्ये फाइल पर्यायं ततः च सवे एस् पर्यायं नुदतु। अधुना फाइल टाइप पर्यायं नुदतु ततः च एचटीएमएल प्रलेखं नुदतु तथा च धनुरावरणे ओपनॉफिस.org राइटर पर्यायं नुदतु। असौ पर्यायः प्रलेखस्य कृते .html एक्सटेन्शन् कल्पयेत्। सवे पिञ्जं नुदतु। इदानीं संवादपिटके आस्क व्हेन नोट् सेविंग इन् ओडीएफ फॉर्मेट् पर्याये अङ्कयतु। अन्ते कीप करेंट फॉर्मेट् पर्यायं नुदतु। भवान् पश्यति यत् .html एक्सटेन्शन् सह प्रलेखः रक्षितः। स्टैण्डर्ड् टूलबार मध्ये केवलं एक्स्पोर्ट् डायरेक्टली एस् पीडीएफ पर्यायं नुदित्वा पीडीएफ फॉर्मेट् मध्ये अपि एनं प्रलेखं निर्यातुं शक्येत। यथा पूर्वं यत्र रक्षितुम् इच्छति तत् स्थानं चिनोतु। अथवा मेनु बार मध्ये फाइल पर्यायं नुदित्वा ततश्च एक्स्पोर्ट् एस् पीडीएफ पर्यायं नुदित्वा इदं कर्तुं शक्यम्। दृश्यमाने संवादपिटके एक्स्पोर्ट् नुदतु ततः च सवे पिञ्जं नुदतु। पीडीएफ सञ्चिका निर्मिता भवेत्। फाइल ततः च क्लोज़ नुदित्वा एनं प्रलेखं पिदधामः। ततः लिब्रियोफिस राइटर मध्ये विद्यमानः प्रलेखः कथम् उद्घाट्यः इति पठामः। वयं resume.odt इति प्रलेखम् उद्घाटयामः। विद्यमानं प्रलेखम् उद्घाटयितुम् उपरितन मेनु बार मध्ये फाइल मेनु नुदित्वा ओपेन पर्यायं नुदतु। भवान् पश्यति यत् पटले संवादपिटकः आविर्भवति। अत्र धारिकां शोधयतु यत्र स्वप्रलेखः रक्षितः। संवादपिटके उपरितन वामकोणे स्मॉल पेन्सिल बटन नुदतु। टाइप a फाइल नमे इत्यस्य नाम इदं लोकेशन बार क्षेत्रम् उद्घाटयेत्। अत्र इष्टसञ्चिका नाम लिखतु। अथ वयं रेजुमे इति सञ्चिका नाम लिखामः। अधुना रेजुमे इति नाम्नः सञ्चिका आवली आविर्भवति यतः resume.odt चिनोतु। अधुना ओपेन पिञ्जं नुदतु। भवान् पश्यति यत् resume.odt सञ्चिका उद्घाट्यते। अथवा उपरितन टूलबार मध्ये ओपेन चित्रकं नुदित्वा ततः च अग्रिम प्रक्रियां यथावत् कृत्वा भवान् विद्यमान सञ्चिकाम् उद्घाटयितुं शक्नोति। .doc तथा च .docx उपयुज्य अपि भवान् राइटर मध्ये सञ्चिकाम् उद्घाटयितुं शक्नोति ये माइक्रोसॉफ्ट वर्ड मध्ये उपयुज्येते। अथ सञ्चिका कथं परिवर्त्येत, समाननाम्ना कथं च रक्ष्येत इति पठामः। मूषकस्य वामपिञ्जं नुदित्वा ततश्च अक्षरसहितं इदं कर्षित्वा रेजुमे इति अक्षरं चिनोतु। इदम् अक्षरं चिनुयात् प्रकाशयेत् च। अधुना मूषकस्य दक्षिणं त्यजतु। तथापि अक्षरं प्रकाशितं भवेत्। अधुना स्टैण्डर्ड् टूलबार मध्ये बोल्ड चित्रकं नुदतु। इत्थं तत् स्थूलाक्षरं भवेत्। इदानीम् अक्षरं केन्द्रस्थं कर्तुं टूलबार मध्ये सेन्टर्ड इति चित्रकं नुदतु। भवान् पश्यति यत् अक्षराणि पटलस्य केन्द्रे आगतानि। अधुना अक्षराणाम् आकारं वर्धयेम। अथ टूलबार मध्ये फोंट साइज़ क्षेत्रे अधस्तनबाणं नुदतु।
ड्रॉप डाउन मेनु मध्ये 14 इत्यत्र नुदाम अथ अक्षराकार 14 इति वर्धित अधुना फोंट नमे क्षेत्रे अधस्तनबाणं नुदतु तथा च अण्डोटम् इति फोंट नाम चिनोतु टूलबार मध्ये सवे चित्रकं नुदतु भवान् पश्यति यत् परिवर्तनं कृत्वा अपि सञ्चिका समाननाम्ना एव रक्षिता एकवारं स्वप्रलेख रक्षित अपि च यदि पिधातुम् इच्छति तर्हि मेनु बार मध्ये फिले मेनु नुदतु क्लोज़ पर्यायं च नुदतु इदं त्वत् सञ्चिकां पिदध्यात् लिब्रियोफिस व्रिटर विषयकं स्पोकेन ट्यूटोरियल् अत्र समाप्यते यत् पठितं तत् संक्षेपेण व्रिटर परिचय व्रिटर मध्ये विविध टूलबार्स नूतन विद्यमान च प्रलेख कथम् उद्घाट्य व्रिटर मध्ये प्रलेख कथं रक्ष्य व्रिटर मध्ये प्रलेख कथं पिधातव्य व्यापिका परीक्षा व्रिटर मध्ये नूतनं प्रलेखम् उद्घाटयतु practiceओड्ट् इति नाम्ना रक्षतु थिस् इस् माई फर्स्ट असाइनमेंट इति अक्षराणि लिखतु सञ्चिकां रक्षतु अक्षरम् अधोरेखितं करोतु अक्षराकार 16 इति वर्धयतु सञ्चिकां पिदधातु अधस्तनसंधाने स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयत् चलच्चित्रम् उपलभ्यते भवत् समीपे उत्तमं बैण्डविड्थ नास्ति चेत् तद् अवारोप्य द्रष्टुं शक्यम् वयं स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयाम वयं परीक्षाम् उत्तीर्णेभ्य प्रमाणपत्रम् अपि दद्मः कृपया अधिकज्ञानार्थं spoken tutorialorg इत्यत्र संपर्कं करोतु स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पभाग य नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी म्हृद् भारतसर्वकारेण साहाय्यीकृत spoken tutorialorg/nmeict-intro इत्यत्र अस्य अधिकज्ञानम् उपलभ्यते एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतं संपर्कार्थं धन्यवादाः